विधीन्द्रादिमृग्या गणेशाभिधामे विदत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्दं न जानामि पद्यं न जानामि गद्यम्। चिदेका षडास्या हृदि द्योतते मे मुखान्निह सरन्ते गिरश्चापि चित्रम्। मयूरादिरूढं महावाक्यगूढं मनोहारि देहं महाचित्तगेहम्। महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गतामानवामि भवाम्बोधिपारं गतास्ते तदैवा। इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यदब्धेस्तरङ्गालयं यान्ति तुङ्गा तदैवापदसन्निधौ सेवतां मे। इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम्। गिरौ मन्निवासे नरायेधिरूढा स्तदा पर्वते राजते तेधिरूढा। इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्बोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले। गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्चन्नमाणिक्यमञ्चे। समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणद्धं सखे मञ्जुलेत्यं तसोणे मनोहारि लावण्य पीयूषपूर्णे। मनः षट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणी मेखला शोभमानाम्। लसद्दीमपटेन विद्योतमानं कटिं भावये स्कन्दते दीप्यमानाम्। पुलिन्देशकन्या घनभोगतुङ्गा स्तनालिङ्गनासक्त काश्मीररागम्। नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम्। विधौ क्लुप्तदण्डान् स्वलीलाद्रुताण्डा निरस्ते बसुण्डां विशत्कालदण्डान्। हतेन्द्रारिषण्डान् जगत्त्राणसौण्डान् सदा ते प्रचण्डान् श्रूये बाहुदण्डान्। सदा शारदाः षण्मृगाङ्कयदिष्युः समुद्यन्त एव स्थिताश्चेत् समन्तात्। सदा पूर्णबिम्बाः कलङ्कैश्च हीना स्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम्। स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावलीभृङ्गसङ्गोज्ज्वलानि। सुदास्यन्ति बिम्बाधराणि ससूनो तवालोकये षण्मुखाम्बोरुहाणि। विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यं दिषु द्वादशस्वीक्षणेषु। मयि
ईषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेसि जीवेति षड्धा जपन्मन्त्रमीशो मुदा जिघ्रतेयान् जगद्भारभृद्भ्यो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामश्चलत्कुण्डलश्रीलसद्गाण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनुजः इहायाहि वत्सेति हस्तान् प्रसार्य ह्वयत्यादराच्चं करे मातुरङ्कात् समुत्पत्यतातं श्रयं तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारे ससूनो गुहस्कन्दसेना पते शक्तिपाणे मयूरादिरूढा पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनादे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपा दहच्चिन्दिबिन्दीति मां तर्जयत्सु मयूरं समारुह्य मा वैरिति त्वं पुरः शक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्दे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया सूरनाम हतस्तारकसिंहवक्तृश्च दयितः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि ख्यामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममादिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयार्सः प्रमेह ज्वरोन्मादगुल्मादिरोगमहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशि स्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना मम शेषभावाः मुनीनामुदाः नृणां भक्तिभाजा मभीष्टप्रदाः सन्ति सर्वत्र देवा नृणामन्त्यजानामपि स्वाब्ददाने गुहद्देवमन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वादनारी गृहे ये मदीया यजन्तो नमन्तः स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगाः पक्षिणो दंसकाये च दुष्टा तदा व्याधयो बाधकाये मदङ्गे भवज्जक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैला जनित्री पिता च स्वपुत्रापराधं सहेते न किं देवसेनादिनादा अहं चाति बालो भवान्
क्षमस्वापराधं समस्तं महेश। नमः केकिने सन्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदाने ससूनो। भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायुज्यमन्ते नरः सः। इति श्री सुब्रह्मण्य भुजङ्ग स्तोत्रं सम्पूर्णम्।